नमस्ते प्रिय प्रेक्षकाः सम्प्रति वार्ताः श्रूयन्तां प्रवाचकः डॉक्टर मारार्जी। भारतराष्ट्रस्य आधारभूतस्य परिस्थितिवादस्य रूपीकरणं कृतः प्रशस्त परिस्थितिशास्त्रज्ञश्च श्री माधव गाड्गिल महोदयः महाराष्ट्रराज्ये पूना नगरे दिवङ्गतः आसीत्। स्वयं महात्मा 84 वयस्कः आसीत्। तद्दिने एव सायङ्काले अस्य अन्त्येष्टिः पूणानगरे वैकुण्ठश्मशाने सम्पन्ना अभवत्। परिस्थितिं भारत सामूहिक संस्कृति राष्ट्रीय मेखलासु आनेतुम् अस्य योगदानं महत्तरमासीत्। केन्द्र राज्य सर्वकारयोः पारिस्थितिकनयेषु निर्णायकस्वाधीनं कार्यान्वयने स्वयं प्रत्यक्षे एव अवर्तत। निरस्तान् विषयान् रङ्गे आनीय तस्मिन् विषये तूष्णीं स्थित्वा तीव्रनिर्णयान् आनेतुं सः कठिनं यत्नं चकार च। हार्वर्ड् सर्वकलाशालायाः पठनात् परं भारतीयविज्ञानसंस्थाने 30 वर्षं यावत् सः कर्म अकरोत्। पश्चिमघट्टसंरक्षणपठनेषु नेतृत्वं कुर्वन् स्वयं प्रधानमन्त्रिणः शास्त्रोपदेशकसभा अङ्गश्च आसीत्। आदराञ्जलयः। तमिळ्नाडुराज्यस्य प्रधान उत्सवः भवति पोङ्गल् उत्सवः। अस्मिन् वर्षे पोङ्गल् उत्सवः आचरितुं प्रधानमन्त्री श्री नरेन्द्रमोदी महोदयः तमिळ्नाडुराज्यम् आगच्छेत् इति भाजपा संघः न्यवेदयत्। तिरुप्पूर् ईरोड् प्रदेशः अभिभाव्य कोङ्गुमेखला जिल्लायामेव प्रधानमन्त्रिणः आगमनम्। एकवारं तत्समये 10,000 वनिताभिः साकमेव उत्सवमाचरितुं पद्धतिः। आगामिनि निर्वाचने नरेन्द्रमोदी महोदयस्य तमिळ्नाडुराज्यप्रवेशनम् आवेशं जनयेयुः इति भाजपा संघः प्रत्याशा प्रकटयति स्म। रामेश्वरे काशी तमिळ् संगम समापन समारोहे पुदुक्कोट्टे देशे भाजपा संगमे च स्वयं भागभाग् भवेत्। तमिळ् ग्रामीणमेखलासु भाजपा संघस्य सान्निध्यं शक्तिं च वर्धापयितुं नरेन्द्रमोदी महोदयस्य सन्दर्शनम् उपकरिष्यति इति मन्यते। धन्यवादः।